ऋग्वेदीयं नासदीयसूक्तम्। ॐ नासदासीन्नो सदासीत्तदानीं नासीद्रजो नो व्योमा परो यत् किमावरीवः कुहकस्य शर्मन्नम्बः किमासीद्गहनं गभीरम्। ॐ न मृत्युरासीदमृतं न तर्हि न रात्र्या न आसीत् प्रकेतः आसीदवातं स्वधया तदेकं तस्माद्धान्यन्न परः किञ्चनास। ॐ तमासीत् तमसा गूढमग्रे प्रकेतं सलिले सर्वमाइदं तुच्छ्येनाभ्वपिहितं यदासीत् तपसस्तन्महिना जायतैकम्। ॐ कामस्तदग्रे समवर्तताधिमनसो रेतः प्रथमं यदासीत् सतो बन्धुमसति निरविन्दन् हृदि प्रतीष्या कवयो मनीषा। ॐ तिरश्चीनो विततो रश्मिरेषाम् अधस्विदासीदुपरि स्विदासीत् रेतोधा आसन्महिमान आसन् स्वधा अवस्थात् प्रयतिः परस्तात्। ॐ को अद्धा वेद क इह प्रवोचत् कुत आजाता कुत इयं विसृष्टिः अर्वाग्देवा अस्य विसर्जनेन अथा को वेद यथा बभूव। ॐ इयं विसृष्टिर्यत आबभूव यदि वा दधे यदि वा न यो अस्याध्यक्षः परमे व्योमन् सोऽङ्गवेद यदि वा न वेद इति नासदीयसूक्तम्।